जय श्री राम जय हनुमान संकट मोचन कृपानंद, जय श्री राम जय हनुमान संकट मोचन कृपानंद। एक वंदे दुसारदा प्लया शुभस्ताया बिना प्रदनित कराया श्वेत पद्मासना या ब्रह्माचु शंकरी श्यामां पातु सरस्वती भगवती निषेधन करव। ओम श्री परमात्मा, ओम श्री परमात्मा। जय हिंद, जय भारत में आप सबका स्वागत है। मैं राम निशा आपसे निवेदन करता हूँ, चैनल को सब्सक्राइब करें, लाइक करें, शेयर करें। सत्य के साथ, सनातन के साथ, धर्म के साथ, विचार के साथ, बुद्धि के साथ, विश्वास के साथ, परंपरा के साथ, विरासत के साथ, अपनों के साथ, राष्ट्र के साथ, दुनिया के साथ, समुद्र के साथ, जल के साथ, वायु के साथ, अग्नि के साथ, आसमान के साथ, सूर्य के साथ, चंद्रमा के साथ, पर्यावरण के साथ, मानवता के साथ, दानवता को जो नष्ट करे उसके साथ, ज्ञान के साथ, विज्ञान के साथ, परंपरा के साथ, विरासत के साथ, संस्कृति के साथ, सभ्यता के साथ, संस्कार के साथ, पूर्वजों के साथ, आने वाले कल के साथ हम लोग खड़े थे, खड़े और खड़े रहेंगे। हम रहें या ना रहें, ये राष्ट्र रहनी चाहिए, हम रहें या ना रहें, सत्य रहनी चाहिए, हम रहें या ना रहें, सनातन रहनी चाहिए, हम रहें या ना रहें, धर्म रहनी चाहिए। संसार में धर्म एक था, एक है और एक ही रहेगा। संसार में कभी धर्म दूसरा, जो भी संसार में सत्य है वही सनातन है, जो सनातन है वही धर्म है। शुरू करते हैं आज हम लोग श्री दुर्गा सप्तशती पाठ का 12वां अध्याय, द्वादशो अध्याय पूर्ण करेंगे संस्कृत भाषा में। देवी चरित्रों के पाठ का महात्म्य। ध्यानम। ओम विद्युत्याम संप्रभाम मृग पति अस्कंध स्थितां भूषणा कन्याभिः करवालखेट बिल सध्यस्थाभिरा सेवितां हस्ते चक्रगदा शिखेट विशिखांशापं गुणं तर्जनी बिभ्राण मन लात्मिका शशिधरा धरां दुर्गा त्रिनेत्रां भजे। ॐ देव्योवाच एभिः अस्तेभ्य मां नित्यम् अस्तोष्यते यः समाहितः तस्याहं सकलां बाधा नाशयिष्याम्य स्वयं। मधुकैटभनाशं च महिषासुरधातनं प्रति यस्यन्ति ते तद्वद्वधः शुम्भनिशुम्भयोः अष्टाम्यां च चतुर्दश्यां नवम्यां चेकचेतसः श्रोष्यन्ति चैव वे भक्त्या मम माहात्म्यमुत्तमं न तेषां दुष्कृतं किञ्चित् दुष्कृतो न चापदः भविष्यति न दारिद्र्य न चैवेकेटव्योजनं शत्रुस्तो न भयं तस्य तस्युतो वा न राजतः न शस्त्रानलो तोध्येतं विगां तस्माने मे तु महात्म प्रपटिस्तव्यं समाहिते श्रोतव्यं च यदा भक्त्या परं स्वत्ययन्हि ततः उपसर्गानशो सास्तु महामारी समुद्यवान् तथा तथा त्रिविध मुक्ता माहात्म्य साम्येन्यो मे यत्रेत्य पठयते साम्यान्त्य नित्य मायतने मम यदा तु तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितं बलिप्रदाने पूजा। यावानि कार्ये महोत्सर्वे सर्वममेतुषिते मुच्यार्तचास्वमेव च ज्ञानता अजानता वापि बलिपूजा तथा कृतां प्रतिक्षिप्याम्यहं प्रीत्या वहिन होम्यं तत् कृतं शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममेत्य महात्मन्ये श्रुत्वा भक्ति समन्वितः सर्वबाधा विनिर्मुक्तो धनधान्यकृतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। श्रुत्वा ममेत्वमात्मि तथा सोत्मिति शुभां पराकर्म च यो धृतिषु जायते निर्भय पुमान्। रे पर्वसंक्षय यान्ति कल्याणं चोपद्यते नन्दते च कुलं पूषां महात्म्यं मम शृणुष्वतां शान्ति कर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रह पीडासु चोक्रासु महात्म्यं शृणुयान्यमम् उपसर्गाः शर्मयान्ति ग्रहपीडाश्चितारुणा दुःस्वप्नः च निवृदिष्टं सुस्वप्नमुपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकं सन्धातभेदि च अनिर्णा मैत्रीकरणमुत्तमं दुर्वृत्तानां शेषाणां बलहानिकरं परं रक्षोभूता पिशाचानां पठनादेव नाशनं सर्वमामेत्वमात्मि मम सान्निधिकारकं पशु पुष्पार्धे दूर्वेश्य गन्धर्वद्भिश्च धोत्मे विप्राणां भोज निरेहो मे प्रोक्षणाव्रिये अनिर्षं अनिश्चे विविधैर्भोर्गे प्रधानैर्वत्यसरेण या प्रीतिर्मे क्रियते सास्मिनि सकृतचरित्रश्रुति सूत्रं हरति पापानि तथा आरोग्यं प्रयच्छति रक्षा करोति भूतेभ्यो जन्मनां कीर्तनं मम युध्यसु चरितं यन्मे दुष्टदैत्य निर्वहं तस्मिन् च्युते वैरीकृतं भयं पुंसां न जायते यस्याभिः स्तूयते यास्य ब्रह्मर्षि कृता ब्राह्मणा च कृतास्तास्तु पृच्छन्ति गवां मतिम् अरण्ये प्रान्ते वापि। आवाहने परिवारित तत्योष्मृतः चुन्ये गृहीतो वापि शत्रुभिः सिंहव्याधुनु यातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो वन्द्यो वन्दिगतो अपि वा आघूर्णितो वा तेन स्थितः पोते महार्णवे पततिस्तु चापि शस्त्रेषु संग्रामे भृशदारुणे सर्वाबाधासु घोरासु वेदानभ्येतुमपि वा अस्मरण्यमेतति नरो मुच्येत संकटात् मम प्रभावात् तस्य वैरिणस्तथा दुरादेव पलायन्ते अस्मरन्ति मम। ऋषिवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तर्धीयत तो ते अपि देवा निराताङ्गा स्वाधिकारान् यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिर्हतारयः दैत्याश्च देव्या निहते शुम्भे देवरीपो युधे जगद्विध्वंसिने तस्मै महोग्रे अतुलविक्रमे निर्भयो निशुम्भे च महाप्रिये शेषां पातालयामाययुः। एवं भगवती देवी सा नित्यापि पुनः पुनः संभयो कुरुते भूप जगत् परिपालनं तथेन्युते विश्वं सेव्य विश्वं प्रसूयते या प्रसूयते सा याचिता स विज्ञाने तुष्टा स्ते पृच्छति व्याप्ति तयेत सर्व ब्रह्माण्डे मनुजेश्वर महाकाले महामारीस्वरूपया सेविकाले महामारी सेवि सृष्टिर्भवत्यजा स्थितं करोति भूतानां सेवकाले सनातनी भवकाले नीनां सेविलक्ष्मीर्वृद्धिप्रदा गृहे सेवाभावे तथा अतथा अलक्ष्मीर्विनाशायो पजायते। अस्तुता सम्पूजते पुष्पैर्धूपगन्धादिभिस्तदा तदा ददाति वित्रं पुत्रस्य मतिं धर्मे गतिशुभाम्। ॐ इति मार्कण्डेय पुराणे शर्वाणिके मन्वन्तरे श्री देवी महात्म्य फलसाधु द्वादशोऽध्याय वाचितं अर्धश्लोके श्लोक एवं 41 एवं आदि 671। त्रयोदश्यो अध्याय यानी 13वां अध्याय पूर्ण कर रहे हैं। सुरथ और वैश्य को देवी का वरदान। ध्यानम ओम बालार कमंडल लाभासाम चतुर बाहु त्रिलोचनाम पाशांगकुश वराभीतिर्धारयन्ति देवी शिवा भजे ओम ऋषिवात्। एतते कथितं भूया देवी महात्म्यमुत्तमम् एव प्रभावां सा देवी एतं धार्यते जगत् विद्या तथैव क्रियते भगवती विष्णुमाया तया त्वमेष वैश्यस्य तथैवान्ये विवेकिनः मोहन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुभे महाराजा शरणं परमेश्वरीम् आराधिता सेवनीनां भोगस्वभरपौरगदा। मार्कण्डेयवाच इति तस्य वचः श्रुत्वा सुरथः स नराधिपः प्रणिपत्य महाभागं तं ऋषिं सतीस्तव्रतं निर्विण्यो अतिमत्त्वेन राज्याप्रहरणेन च जगाम सत्य अस्तपसे स च वैश्यो महामुनि संदर्शनामत्वा नदीपुलेन संसिता स च वैश्य अस्तपस्ते देवी सुक्तं परं जगपन तो तस्मै फूलेन दिव्या कृत्वा मूर्ति महीमतिम् अरणा चक्र पुष्यां पुष्प धृताग्निभे निराहारा यताहारा तन्मयस्को समाहितो तदस्तोस्तो बलिं चैव निज गात्राशृङ्गोचितम् एवं समाराध यतो स्त्रीभिर्वर्षैर्यतात्मनो परितुष्टा जगद्धात्री प्रत्यक्षवाहचण्डिका यत्प्रार्थिते त्वया मवे त्वया दिव्युवाच यत् प्रार्थते त्वया भूप त्वया च कुलनन्दिनी मत्सत्त्वा प्राप्येतां सर्वपरितुष्ट तदामि मार्कण्डेयवाच ततो वर्वे नीपो राज्यं विभ्रंस्य जन्मनि अत्रैव च निजं राज्यं हतशत्रुबलं बलात् सोऽपि वैश्यस्ततो ज्ञानं वप्रे निर्विणानामानुषः मेमित्य हमीति प्राज्ञः साङ्गविच्छोतिकारकम्। Receive Divya स्वलभिर्होभिर्निपते स्वं दिव्यवाच स्वलभिर्होभिर्निपते स्वयं राज्यं प्राप्स्यते भवान् हत्वा रिपून् अस्खलितं त्वा तत्र भविष्यति मृतस्य भूयः सम्भ्रान्ति यर्णः देवाद्विः स्वतः सर्वाणिको नाम मनुर्भवान् ब्रूहि भविष्यति वैश्वर्य त्वया यच्छ वरो अस्मतोरभिवाञ्छितः तत् पृच्छामि संसिद्धे तव ज्ञानं भविष्यति। मार्कण्डेयवाचिति दत्त्वा तयोर्देवी यथाभिलषितं वरं बभूवान्तर्हिता सत्यो भक्त्या तभयामभिष्टुता। एवं दिव्या परं लब्ध्वा सुरथ क्षत्रियवर्षभः जन्म समासाद्य सर्वाणि भविता मनु। एवं दिव्या वरं लब्ध्वा सुरथा क्षत्रियर्षभः सूर्याजन्म समासाद्य सर्वाणि निर्भविता मनु। क्लिंग ओम इति मार्कण्डेय पुराणे सर्वाणि के मन्वन्तरे देवी महात्म्य सुरथा वैश्य your रवप्रधानं नाम त्रयोदश अध्याय वाच 6 अर्ध श्लोके 11 श्लोका 12 एवं 29 एवमादितः 700 समस्ता वाच मंत्र 67 अर्ध श्लोका 72 श्लोका 535 अवधानानि 66। इस प्रकार से हम लोग का ये पूर्ण हुआ। आप सबको सत्संग में जय श्री हरि, जय श्री हरि, जय श्री हरि। अब हम लोग देवी की आरती गा लेते हैं। जय गे जननी जय जय माँ, जय गे जननी जय जय, भयहारिणी भवतारिणी, भयहारिणी भवतारिणी, भवभामिनी जय जय माँ, जय गे जननी जय जय। तुम ही सत चित सुखमय शुद्ध ब्रह्म मेरो पाए माँ, शुद्ध ब्रह्म मेरो पा, सत्य सनातनी सुंदर, सत्य सनातनी सुंदर, पैरे शिव शोर भूपा माँ, जय जननी जय जय। आदि अनादि अनाम अभिचल। बिचल बिनासी, कमल अनंत अगोचर, अनंत अगोचर, जे आनंद राशि माँ जग जननी जय जय। बिकारी अधहारी अकल कलाधारी माँ, अकल कलाधारी, करता विधि भरता है, करता विधि भरता है, हरे संघारी कारी माँ जग जननी जय जय। तुम विधि बधोरा माँ, तुम ओ माँ माँ या हे माँ, ओ माँ माया, मोले प्रकृत विद्या तुम, मोले विद्या तुम जननी जाया माँ जग जननी जय जय। राम कृष्ण तुम सीता ब्रज रानी राधा माँ, ब्रज रानी राधा, तुम बंछा कल्पद्रुम, तुम बंछा कल्पद्रुम, हारिणी सब बाधा माँ जग जननी जय जय। दश विद्या नव दुर्गा नाना शस्त्र कराए माँ, नाना शस्त्र करा, अष्ट मातृका योगिन, अष्ट मातृका योगिन, नव नव रूप धरा माँ जग जननी जय जय। तुम पर धाम निवासी महाविलासिनी, तुम्हें माँ महाविलासिनी, तुम्हें श्मशानी बिहारी, तुम्हें श्मशानी बिहारी, तांडव लाशिनी तुम माँ जग जननी जय जय। सुर मुनि मोहनी सौम्या तुम शोभा माँ, तुम शोभा धरा, विभीषण विकट स्वरूपा, विभीषण विकट स्वरूपा, प्रलयमयी धारा माँ जग जननी जय जय। तुम स्नेह सुधामय, तुम अति गरल मनाए माँ, तुम अति गरल मना, रत्न विभूषित तुम ही, रत्न विभूषित। तू ही अस्तित्व मां जग जननी जय जय मूलाधारिणी भाष्य य परसिंध प्रदेम अपरसिद्ध प्रदे कालातीता काली कालातीता काली कमला तुम वर दे मां जग जननी जय जय शक्ति शक्ति धर तुम ही नित्य भेदमयी मां नित्य भेदमयी भेद प्रदर्शनी वाणी भेद प्रदर्शनी वाणी विमल भेद त्रयी मां जग जननी जय जय हम अति दीन दुखी मां विपत जाल घेरे मां विपत जाल घेरे है कपोत अति कपटी है कपोत अति कपटी पर बालक तेरे मां जग जननी जय जय निज स्वभाव वश जननी दया दृष्टि की जय मां कृपा दृष्टि की जय मां क्षमा दृष्टि की जय करुणा कर करुणा में करुणा कर करुणा में शरण शरण दीजय मां जग जननी जय जय मां जग जननी जय जय मां जग जननी जय जय भयहारिणी भवतारिणी भयहारिणी भवतारिणी भवभामिनी जय जय मां जग जननी जय जय। बोल दुर्गा महारानी की जय, लक्ष्मी महारानी की जय, सरस्वती महारानी की जय, काली महारानी की जय, राधा महारानी की जय, सीता महारानी की जय, पार्वती महारानी की जय, प्रणाम महारानी की जय, देवी कन्याकुमारी की जय, पृथ्वी महारानी की जय, भारत माता की जय, पितर देवी की जय, पितर देवता की जय, गंगा महारानी की जय, जमुना महारानी की जय, कमला महारानी की जय, बाबा बैद्यनाथ की जय, बाबा वासुनाथ की जय, बाबा अमरनाथ की जय, बाबा ओंकारेश्वरनाथ की जय, महाकालेश्वरनाथ की जय, बाबा भैरव की जय, बाबा वीरेश्वर की जय, बाबा काशी विश्वनाथ की जय, बाबा उग्रनाथ की जय, बाबा केदार की जय, बाबा सोमनाथ की जय, बाबा रामेश्वरम की जय, राम परिवार की जय, सीता परिवार की जय, राधा परिवार की जय, कृष्ण परिवार की जय, गणपति परिवार की जय, कार्तिकेय परिवार की जय, कुबेर जी परिवार की जय, शुभ परिवार की जय, लाभ परिवार की जय, रीति परिवार की जय, सिद्धि परिवार की जय, स्वास्तिक परिवार की जय, ओम परिवार की जय, कश्यप परिवार की जय, नाग परिवार की जय, गाय परिवार की जय, किन्नर परिवार की जय, तुलसी परिवार की जय, बाबा हनुमान जी परिवार की जय, बाबा विश्वकर्मा परिवार की जय, बाबा देवार की जय, स्थान देवता की जय, कुल देवता की जय, ग्राम देवता की जय, इष्ट देवता की जय, शब देवन की जय, शब तीर्थन की जय, गुरु महाराज की जय, माता पिता की जय, सकल समाज की जय, सकल परिवार की जय, धर्म की जय हो, अधर्म का नाश हो, प्राणियों में सद्भावना, विश्व कल्याण, महादेव बाम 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 भो। श्री रामचंद्र कृपालु भजु मन हरन भय दारुण नव कंज लोचन कंज मुख कर कंज पद कंजारुण कंदर्प अगणित अमित छवि नव इल नीरद सुंदरं पटपीत मानहु तरित रुचि शुचि नामि जनक सुतावर दजु दीन बंधु दिनेश दानव निकंदन रघुनंद आनंद कंद कौशल चंद्र दशरथ नंदन तेरे मकुट कुंडल तिलक चारु उधार विभूषण आदान भुज शर चाप धरि संग्राम जित कर दोषण इति भदित तुलसीदास शंकर समुनि मन रंजन मम हृदय कंज निभाष करु कामादि कलदल गंजन जय जनक नंदन जगत बंदन जन अनंदन जानिके रघुवीर नयन चकोर चंद्रन बल्लभा प्रिय प्राण के तब कंज पद मकरंद शोभित जोगी जन मन हल किए करिपान बिनु तनु आन हिय निब्रान सुख आनंद हिय सुख खानि मंगल जान जिय जर जानि शरण जो जातु है रघुनाथ सब सुख सात करि निज हाथ एहि बिकातु है। ब्रह्मादि शिव शनिकादि शूरपति आदि निज मुख भाषहि तब कृपा नयन कटाक्ष चित्त बन दिवस निशि अभिलाषहि तनु पाए तुम्हि बिहाय जनमति आन मान सुसेबहि हत भाग्य शूर करु त्याग करी अनुराग रैनो से बही इहो आश रघुबर दास के सुख राश पूरण कीजिए निज चरण कमल स्नेह जनक विदेह यह बर दीजिए मन जाहि राचौ मिले सोबर सहज सुंदर श्याम करुणा निधान सुजानशील स्नेह जानत रावरो ति गौरी शेष सुनिशिय सहित हिय हर्षित अली तुलसी भवानी पूज्य पुनि पुनि मोदित मन मंदिर चली जान गौरी अनुकूल श्री रामचंद्र भगवान की जय पवन सुत हनुमान की महापति महादेव की हर महादेव बाम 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 बाम। नमामि शमीशान निर्वाणरूपं विभं व्यापकं ब्रह्म वेदस्वरूपं निजं निर्गुणं निर्विकल्पं निरेहं चिदाकाशमोकाशे भाषं भजेहं निराकारमोंकार मूलं तुरीयं गिरा ज्ञान गोतीत मीशं गिरीशं करालं महाकाल कालं कृपालं गुणागार संसार सारं नतोऽहं तुषारातिशङ्कासे गौरं गम्भीरं मनोभूतकोटि प्रभासि शरीरम् अस्य पुरन्नं मौले नीचारु गंगा लशब्द भाल भालेन्दु कंठे भुजंगा चलत कुंडलं शोभ्र नेत्रं विशालं प्रसन्नाननं नीले कंठं दयालं मृगाधीश चरमाण्ड मण्डमुण्डमालं ब्रह्मशङ्करं शर्वनाथं भजामि। प्रचण्डं प्रकेष्टं प्रगल्भं परेशं अखण्डं अजं भानु कोटिप्रकाशं त्रहशूलनिर्मूलनं शूलपाणि भजेऽहं भवानी पते भाविगम्यं कलातीतकल्याण कल्पान्तकारी सदा सच्चिदानन्द दाता पुरारी चिदानन्द सन्दोह मोहापहारी प्रसीद प्रसीद प्रभो मन्मथारी। न आवत उमानाथ पादारविन्दं भजन्ति है लोके वरे वानराणं नारदास्पोक्तं प्रेणहर्तोति प्रेरणाय तेषां शम्भु प्रसन्न सर्वमङ्गलमङ्गले शिवे सर्वार्थसाधके शरणे त्र्यम्बिके गौरी नारायण ओं जयन्ती मंगला काली भद्रकाली पाली दुर्गा क्षमा शिवा धात्री स्वाहा स्वाधा नमस्ते। भय प्रगट कृपाला दीन दयाला कौशल्या हितकारी हर्षित महतारी मुनि मनहारी आदि दुर्विचारी लोचन विरामान तन धन श्यामानि विचारी भूषण वनमाला नयन विशाला शोभा सिंध करारी कहित कर जोरी माया गुण ज्ञान बहु मुस्काना वेद पुराण भंता करुणा सुख सागर सबु नागर जेहि गावै सुसंता शोम अमित लागी जन राग भयं प्रकट श्रीकंता ब्रह्मांड निकाय जिन रोम रोम प्रतिवेद है ममोर सोमवासी स्मृति रुपता जब ज्ञान प्रभु मुस्कान चरित्र बहुत कई कथा सुनाई मात जाई जय प्रकार सुध प्रेम लय माता पुण्य बोली सोम दुलित होत्याश्य रूपा कि यह शीला पेशीला यह सुख परम अनुपा सुनि बचन सुजान उठाना होई बालक सुरूपा यह चरित्र जोगावे हरि पद पाव तेन रह का विप्रधे सुर संधि दालिन्य मन विचारिन कमाय बोली श्याव रामचंद्र भगवान की पवन सुत हनुमान की जय, उमापति महादेव की जय, हर हर महादेव की जय, हर हर महादेव पाम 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 पाम। श्री।